स्टार्ट. नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः. सर्वेभ्यो नमो नमः. अहमस्मि वक्रमण्डल. अहं केन्द्रीय संस्कृत विश्वविद्यालये श्री महाराजा रणवीर सिंह परिसरे शिक्षाशास्त्र विद्याशाखायाः द्वितीयवर्षस्य छात्र अध्यापकः अस्मि. साम्प्रतिक अस्माकं केन्द्रीय संस्कृत विश्वविद्यालये शिक्षाशास्त्र विद्याशाखायाः द्वितीयवर्षे पाठ्यक्रमः अस्ति. तत्रैव समावेशात्मकशिक्षा इति विषये कक्षायां विशेष आवश्यकतानां पूर्तये अपेक्षिताः सहकारसेवाः इति विषये इदानीम् अहं किञ्चित् वक्तुम् इच्छामि. साधारणतः विशेष आवश्यकयुक्तानां बालकानां शिक्षणाय कक्षायाम् अधोलिखिताः सहकारसेवाः विशेषज्ञाः अपेक्षिताः भवन्ति. प्रथमतः विशेषशिक्षकः भूमिका अधिगम अक्षमतायुक्तानां दृष्टिबाधितानां श्रवणबाधितानां बौद्धिक अक्षमतायुक्तानां च बालकानां कृते व्यक्तिगतशैक्षिकयोजना निर्माणं. द्वितीयमस्ति कार्यं. पाठ्यवस्तूनाः अनुकूलनं ब्रेल्लिपेः साङ्केतिकभाषायाः प्रयोगः बहुसांवेदिकविधिभिः पाठनम् इति. तृतीयमस्ति RTE 2009 प्लस RPWD Act 2016 अनुगुणं प्रत्येकं विद्यालये भवति एव. अत्रैव द्वितीयं पाठ अस्ति विशेष उपचारकः. एतत् व्यापकपदम्. अत्र बहवः विशेषज्ञाः अन्तर्भवन्ति इति. प्रथमतः वाक्भाषा उपचारकः इत्यस्मिन् अन्तर्गतं प्रथमं पाठम् अस्ति केषां कृते स्खलत्ववचनम् उच्चारणदोषः श्रवणबाधिताः स्वलीनताः मस्तिष्क आघातः इत्यादि युक्ताः बालकाः. एतेषां कार्यमस्ति वक्तुम् अवगन्तुं संवादं कर्तुं च शिक्षणम् AAC यन्त्राणां प्रशिक्षणं दातव्यं. द्वितीयं पायिण्ट् अस्ति शारीरिक उपचारकः इत्यस्मिन् अन्तर्गते प्रथमं पायिण्ट् अस्ति केषां कृते मस्तिष्क आघातः मांसपेशी दुर्बल्यं दिव्यांग इत्यादि युक्ता बालकानां कृते अपेक्षते. इत्यस्य कार्यं भवति स्थलमांसपेशीनां गतिः सन्तुलनम् आसनं च सम्यक्करणं चलनम् उपवेशनं च शिक्षणं. तृतीयं पायिण्ट् अस्ति कक्षायां साहाय्यम्. अर्थात् शारीरिक उपचारकस्य कक्षायां किं साहाय्यम् अपेक्षते. समुचित पीठ आसनयोः स्थानकः चौकटस्य च परामर्शः दातव्यः. तृतीयं पायिण्ट् अस्ति व्यावसायिक उपचारकः इत्यस्मिन् अन्तर्गते प्रथमं पायिण्ट् अस्ति केषां कृते सूक्ष्म गतिदुर्बल्यं संवेदी एकीकरणं समस्या ADHD स्वलीनताः इत्यादि युक्ताः बालकाः इति. द्वितीयमस्ति एतस्य कार्यं किं न लेखनीग्रहणं कञ्चुकबन्धनं कर्तरी चालनं लेखनं च शिक्षणं. कक्षायां संवेदी आहारः दातव्यः. एतस्य भेदः किं भवति. फिजियोथेरपिस्ट् स्थूलगतिः OT दैनन्दिनजीवनस्य सूक्ष्मकार्याणि प्लस् संवेदिविषयाः. अत्रैव चतुर्थं पायिण्ट् अस्ति मनोवैज्ञानिकः परामर्शकः इत्यस्मिन् अन्तर्गते प्रथमं पायिण्ट् अस्ति येषां कृते अपेक्षते मनोवैज्ञानिकः उपचारकः व्यवहारसमस्यायाः सांवेगिकसमस्यायाः अधिगम अक्षमतायाः ADHD इत्यादि युक्ताः बालकानां कृते मनोवैज्ञानिकः परामर्शकः अपेक्षते. इत्यस्य कार्यं भवति व्यवहारः प्रबन्धनः योजनाः सांवेगिकः सहायम् इति. नमो नमः.